राधे राधे। जय श्रीमन्नारायण। श्रीमद् भगवत गीता के 12वें अध्याय के भक्ति योग के श्लोकों को हम शब्द श्रवण करने जा रहे हैं। आइए शुरू करते हैं। श्री गणेशाय नमः। श्री परमात्मने नमः। अर्जुनवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरम् अव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्योपेतास्ते मे युक्ता तमा मताः। ये तमक्षरमनिर्दिश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थम् अचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि नाचिरात् पार्था मय्यवेशितचेतसां। मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुम् अद्योगमाश्रिताः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानम् अभ्यासान् ज्ञानात् ध्यानान् विशिष्यते ध्यानात् कर्मफलस्त्यागात् शान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः कर्ण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी सन्तुष्टा सततं योगी यतात्मा दृढनिश्चयः। मय्यर्पितमनो बुद्धिर्योगमद्भक्त्या शमिप्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षां हर्षभोद्वेगैर्मुक्तो यः स च मे प्रियः। अनपेक्षा सुचिर्दक्षा उदासीनो गतव्यथा सर्वारम्भपरित्यागी यो मद्भक्त्या शमिप्रियः। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुपरित्यागी भक्तिमानः समिप्रियः। समशत्रौ च मित्रे च तथा मानापमानयोः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः। तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतास्थिरमतिर्भक्तिमान् मे प्रियो नरः। ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्त्यास्तेतीव मे प्रिया। श्रीकृष्णार्पणमस्तु।